श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अत एकत्रिंशोऽध्यायः நான்காவது ஸ்கந்தம் 31வது அத்தியாயம். நாரதரது உபதேசத்தால் பிரச்சேதசர்கள் முக்தி பெறுதல். மைத்ரேய உவாச்ச தத உத்பன்ன விஜ்ஞானா அஸ்வதோக்ஷஜ பாஷிதம் ஸ்மரந்த ஆத்மஜே பார்யாம் விஸ்ருஜ்ய ப்ராவ்ரஜன் கிருஹாத் दीक्षिता ब्रह्मसत्रेण सर्वभूतात्ममेधसा प्रतीच्यां दिशि वेलायां सिद्धो भूत्यत्र जाजलिः तान्निर्जितप्राणमनोवचोदृशो जितासनान् शान्तसमानविग्रहान् परे मले ब्रह्मणि योजितात्मनः सुरासुरेड्यो ददृशे स्म नारदः तमागतं त उत्थाय प्रणिपद्यापि नन्द्य च पूजयित्वा यथादेशं सुखासीनमताब्रुवन् प्रचेतस ऊचुः स्वागतं ते सुरर्क्षेद्य दिष्ट्यानो दर्शनं गतः तव संक्रमणं ब्रह्मन् अभयाय यथा रवेः यदादिष्टं भगवता शिवेनाधोक्षजेन च तद्गृहेषु प्रसक्तानां प्रायशक्षपितं प्रभो तन्नः प्रद्योदयात्यात्मम् अज्ञानं तत्त्वार्थदर्शनं येनाञ्जसा तरिष्यामो दुस्तरं भवसागरं मैत्रेय उवाच इति प्रचेतसां पृष्टो भगवान् नारदो मुनिः भगवत् उत्तमश्लोक आविष्टात्मा ब्रवीन् नृपान् नारद उवाच तज्जन्मतानि कर्माणि तदायुस्तन्मनो वचः नृणां येनेह विश्वात्मा सेव्यते हरिरीश्वरः किं जन्मभिस्त्रिभिर्वेह शौक्लसावित्रयाज्ञिकैः कर्मभिर्वा त्रयी प्रोक्तैः पुंसोऽपि विबुधायुषा श्रुतेन तपसा वा किं वचोभिश्चित्तवृत्तिभिः बुद्ध्या वा किं निपुणया बलेनेन्द्रियराधसा किं वा योगेन साङ्ख्येन न्यासस्वाध्याययोरपि किं वा श्रेयोभिरन्यैश्च न यत्रात्मप्रदो हरिः श्रेयसामपि सर्वेषाम् आत्मा ह्यवधिरर्थतः सर्वेषाम् अपि भूतानां हरिरात्मात्मदः प्रियः यथा तरोर्मूलनिषेचनेन तृप्यन्ति तत्स्कन्धभुजोपशाखाः प्राणोपहारा च यदेन्द्रियाणां तथैव सर्वार्हणमच्युतेज्या यतैव सूर्यात् प्रभवन्ति वारः पुनश्च तस्मिन् प्रविशन्ति काले भूतानि भूमौ स्थिरजङ्गमानि तथा हरावेव गुणप्रवाहः एतत्पदं तज्जगतात्मनः परं सकृद्विभातं सविदुर्यथा प्रभा यथा सवो जाग्रति सुप्तशक्तयो द्रव्यक्रियाज्ञानभिदा भ्रमात्ययः यथा नभस्य प्रथमः प्रकाशा भवन्ति भूपान् भवन्त्यनुक्रमात् एवं परे ब्रह्मणि शक्तयस्त्वमूरजस्तमसत्त्वमिति प्रवाहः तेनैकमात्मानमशेषदेहिनां कालं प्रधानं पुरुषं परेशं स्वतेजसाध्वस्तगुणप्रवाहमात्मैकभावेन भजत्वमद्धा धयया सर्वभूतेषु सन्तोष्या येन केन वा सर्वेन्द्रियोपशान्त्या च दुष्यत्याशु जनार्दनः अपहत सकलैषणामलात्मन्यव्रतमेदितभावनोपहूतः निजजनवशगत्वमात्मनो यन् न सरति चित्रवदक्षरः सतां हि
न भजति कुम्मनीषिणां सयुज्यां हरिरदनात्मदनप्रियो रसज्ञः श्रुतदनकुलकर्मणां मदैर्ये विदधति पापमकिञ्चनेषु सत्सु श्रियमनुचरतीं ददर्तिनश्च विपदपदीन् विबुधांश्च यत्स्वपूर्णः न भजति निजभृत्यवर्गतन्त्रः कथम् अमुम् उत्विसृजेत् पुमान् कृतज्ञः मैत्रेय उवाच इति प्रचेतसो राजन्न्याश्च भगवत्कथाः श्रावयित्वा ब्रह्मलोकं ययौ स्वायम्भुवो मुनिः तेऽपि तन्मुखनिर्यातं यशो लोकमलापहं हरे निशम्य तत्पादं ध्यायन्तस्तद्गतिं ययुः एतत्ते विहितं क्षत्तर्यन्मां त्वं परिपृष्टवान् प्रचेतसां नारदस्य संवादं हरिकीर्तनं श्रीशुक उवाच ययेष उत्तानपदो मानवस्यानुवर्णितः वंशप्रियव्रतस्यापि निबोध नृपसत्तम यो नारदात् आत्मविद्यामधिगम्य पुनर्महीं भुक्त्वा विभज्य पुत्रेभ्यः ऐश्वरं समगात्पदम् इमां तु कौशारविनोपवर्णितां शक्तानिशम्याजितवात सत्कथां प्रवृत्तभावोषु कलाकुलो मुनेर्दधारमूर्ध्ना शरणं हृदा हरेः विदुर उवाच सोऽयमद्य महायोगिन् भवता करुणात्मना दर्शितस्तमसः पारो यत्रा किञ्चन गो हरिः श्रीशुक उवाच इत्यानम्यतमां मन्त्र्य विदुरो गजसाह्वयं स्वानां दिदृक्षुः प्रययौ ज्ञातीनां निर्वृताशयः एतद्यशृणुयात् राजन् राज्ञां हर्यर्पितात्मनाम् आयुर्धनं यशस्वस्ति गतिम् ऐश्वर्यमाप्नुयात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे प्रचेतोपाख्यानं नाम 31 अथ चतुर्थस्कन्धः समाप्तः। हरे नमः हरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीकृष्णार्पणमस्तु। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।